संभाषणं यथोचितं मम कवितायाः शीर्षकमस्ति एकोऽस्ति विश्वे मम दिव्यदेशः। कविता उपजाति छन्दसि विरचिता वर्तते। कविता इत्थं प्रारभ्यते। बहन्ति नद्यः सरसाश्च तिभुरा गायन्ति मन्त्रान् वनशैलमध्ये ध्यायन्ति आशां ऋषयस्तटेषु एकोऽस्ति विश्वे मम दिव्यदेशः एकोऽस्ति विश्वे मम दिव्यदेशः संस्पृश्ययं पूर्वाणोष्णरश्मिर्लोकान् समस्तान् कुशलीकरोति हिमालयस्याङ्कविराजितोऽयम् एकोऽस्ति विश्वे मम दिव्यदेशः एकोऽस्ति विश्वे मम दिव्यदेशः अनाथनाथोऽपि सपत्नीकः सन् बभ्रामयस्यां धरणो युगादौ कणे कणे यस्य च देववासः एकोऽस्ति विश्वे मम दिव्यदेशः एकोऽस्ति विश्वे मम दिव्यदेशः सुरम्यगौरीशिखरेणयुक्तो बुद्धस्य शान्त्या जगति प्रसिद्धः वीरैः सदा रक्षितगौरवाढ्यः एकोऽस्ति विश्वे मम दिव्यदेशः एकोऽस्ति विश्वे मम दिव्यदेशः वसन्ति यत्रैव मिथो जनाश्च नानाशु भाषाम्बरवेशभूषा सौहार्दपूर्णं हृदयं दधाना एकोऽस्ति विश्वे मम दिव्यदेशः एकोऽस्ति विश्वे मम दिव्यदेशः एकोऽस्ति विश्वे मम दिव्यदेशः। धन्यवादः।